वार्तावली इति कार्यक्रमस्य अभिनवे एतस्मिन् अंके भवतां समेषां पुनरपि स्वागतम्। अहमस्मि नीतीश भारद्वाजः। अहम् च अस्मि लता वशिष्ठः। पृथिव्यां त्रीणि रत्नानि जलमन्नं सुभाषितम् इति शास्त्र वचनानुगुणं पृथिव्यां उपलब्धेषु त्रिषु रत्नेषु सुभाषितानां गणना भवति। सुभाषितानि हि आचारख्यापकानि अथ कर्तव्यबोधकानि भवन्ति। तर्हि आयान्तु कार्यक्रमस्य समारम्भं नीतिवचनेन सुभाषितेन एव कुर्मः। यशोधिगन्तुं सुखलिप्सया वा मनुष्यसंख्या मतिवर्तितुं वा निरुत्सुकानामभियोगभाजां समुत्सुके वां कमुपैति सिद्धिः। यश प्राप्त करने के लिए, सुख प्राप्त करने की लालसा से अथवा मनुष्यों की संख्या से ऊपर उठने की उत्सुकता न रखकर जो उद्यम अर्थात परिश्रम करते हैं, सिद्धि स्वयं उत्सुक होकर उनकी गोद में आ जाती है। Those who put in effort with no eager expectation for earning fame or aspire for happiness or want to be above the normal run of human beings have success come to them by itself, as if it itself is eager for it. सुंदरम सुभाषितम। दर्शकाः, कार्यक्रमे अग्रिमः अस्ति प्रवाही वार्ता प्रसारण क्रमः। भवन्तः जानन्ति एव यत् एतस्मिन् क्रमे अस्माभिः प्रवाहमय स्वरेण साप्ताहिक्यः घटनाक्रमाः प्रस्तूयन्ते। अविलम्बं तावत् इह समाश्रयन्तु गत सप्ताहावधौ अधिविश्वं समाचरितान् संकलितान् च प्रमुखान् घटनाक्रमान्। महाराष्ट्र विधानसभा निर्वाचनाय प्रचारः तीव्रं जायमानः अस्ति। प्रधानमन्त्री नरेन्द्र मोदी अनारतं महाराष्ट्रस्य नैकेषु स्थलेषु जनसभाः सम्बोधितवान् अथ निजदल प्रत्याशी समर्थने मतदानार्थं जनान् निवेदितवान्। महाराष्ट्रस्य महासंग्रामे अमितशाहं समेत्य महायुति महाविकास अघाडी संयुत्योः दिग्गजाः अपि निर्वाचन प्रचारे सन्ति संलग्नाः। सहैव झारखण्डे हेमंत सोरेनः, राहुल गांधी, शिवराज सिंह चौहानः, हिमंत बिस्वा शर्मा इत्येषः, उत्तर प्रदेशस्य योगी आदित्यनाथः, अखिलेश यादवः च कुर्वन्ति निर्वाचन प्रचारम्। गृहमंत्री अमित शाह नवदिल्ल्यां राष्ट्रियान्वेषणाभिकरणेन आयोजितस्य ऐषमः आतंकवाद निरोधि सम्मेलनस्य उद्घाटन सत्रे भागं गृहीतवान्। सम्मेलनं हि एतद् आतंकवाद निरोध्यन्वेषणेषु अभियोजनमभिलक्ष्य परिवर्तमान वैधानिक संरचनानां अथ अनुभवानां सम्बद्धोत्तम प्रथानां च सहभागितामालक्ष्य उदीयमान प्रविधिभिः सह सम्बद्धानि अवसर प्रत्याह्वानादिकानि आधृत्य विशेष चर्चाभिः समन्वितमासीत्। झारखण्ड महाराष्ट्रयोः जायमानं निर्वाचनम् आलक्ष्य निर्वाचनायोगेन बृहत् कार्यजातं विहितम्। आयोगेन एतयोः राज्ययोः अवैधानि 58.5 शतकोटिरूप्यकाणि, निःशुल्क वस्तूनि, मद्यादि मादक द्रव्याणि, बहुमूल्याभूषणानि च निगृहीतानि सन्ति। निर्वाचन घोषणायाः अनन्तरं महाराष्ट्रे केवलं प्रायः 80.2 शतकोटिरूप्यकाणि अवैधानि निगृहीतानि। तावत् झारखण्ड राज्यात् 58.5 शतकोटिरूप्यकाणि अवैधानि निगृहीतानि। आगामी वर्षे तीर्थराजे प्रयागराजे आयोक्ष्यमाणाय महाकुम्भाय विविधाः सज्जताः समाचरन्ति। महाकुम्भः भव्यः, दिव्यः, सुरक्षितः च भूयात् इत्येतद् हि अस्ति प्रशासनस्य मुख्यं लक्ष्यम्। महाकुम्भे प्रायः 10 कोटिसंख्याकाः श्रद्धालवः रेलयानैः आगच्छेयुः इति अस्ति अनुमानम्। दिल्ल्याम् अथ राष्ट्रिय राजधानी क्षेत्रे च वायु प्रदूषण स्तरः एषु दिवसेषु अत्यन्तं निकृष्ट स्थित्याम् अस्ति। अनेकेषु क्षेत्रेषु वायु गुणवत्ता सूचकाङ्कः 400 अपि अधिकः अङ्कितं गतः। ज्ञेयं यत् वायु गुणवत्तायाः एषः स्तरः अत्यन्तं निकृष्ट श्रेण्यां परिगण्यते, अथ च वर्धमानेन प्रदूषण कारणेन श्वास सम्बद्धानां गभीर रोगाणाम् अपि आशंका अधिका भवति। प्रसिद्धा लोकगायिका शारदा सिन्हा इत्येषा निधनं गता। स्वरकोकिलायाः शारदायाः अन्तिमसंस्कारः पटनानगरे राजकीय सम्मानपुरस्सरं समाचरितं गतः। संयुक्त राज्य अमेरिका देशे राष्ट्रपति पद निर्वाचने डोनाल्ड ट्रंप इत्यस्य विजयः अभवत्। नवनिर्वाचिताय राष्ट्रपतये ट्रंप इत्येतस्मै रशिया देशस्य राष्ट्रपतिः व्लादिमीर पुतिन इत्येषः वर्धापितवान्। उक्तवान् यत् यूक्रेन संकटस्य उचित समाधानाय संवादार्थम् असौ अस्ति सज्जः। शान्ति तुल्यं तपो नास्ति, तोषा न परमं सुखं, नास्ति तृष्णा परो व्याधिः, न च धर्मो दयापरः।
विदुर नीति ग्रंथे समुद्रितस्य एतस्य श्लोकस्य अर्थः अस्ति शांति समानं तपः नास्ति संतोष सदृशं सुखं नास्ति तृष्णा समाना नैव व्याधिः अथ दया समानः नैव कश्चनापि धर्मः एव समुचितं ग्रंथेषु वर्णितानां उत महापुरुषैः उल्लिखितानां एतादृशानामेव शान्ति संतोषयुतानां संदेशानां प्रकाशनार्थं विचारकाः समाजे सन्ततं सन्ति संलग्नाः सर्वथा समुचितं समीक्षकाः सांप्रतं वार्ता सद्य एव समायोजितस्य एशिया वर्तिनः बौद्ध शिखर सम्मेलनस्य यत्र भगवता बुद्धेन प्रसारिताः विश्व शांति करुणादि संदेशाः चर्चितंगताः एहि प्रस्तुयते तावत् सम्मेलन परः वृत्त विशेषः अप दीपो भवा यानी अपना प्रकाश स्वयं बनो यही भगवान बुद्ध का वो विस्तार है जो पूरी मानवता को एक सूत्र में जोड़ता है शांति करुणा सद्भाव भरितेन मनसा एव जगतः उत्कर्षता संभव इत्येव अस्ति भगवतः बुद्धस्य संदेशः एतम् हि भगवतः बुद्धस्य संदेशं संधार्य अखिलमपि जगत् साम्प्रतमपि अस्ति जायमानं लाभान्वितम् संघं शरणं गच्छामि तावत् भगवतः बुद्धस्य धम्मोपदेशानां अर्थात् बुद्धस्य उपदेशानां बुद्धस्य सिद्धान्तानां मानवास्तित्वसम्बद्धानां प्रश्नानां समाधानपराणां विषयाणां मानवमात्रस्य कृते शान्तिमार्गोपदेशानां हि प्रसारणम् उद्दिश्य समये समये अधिविश्वं समायोज्यन्ते विभिन्नाः कार्यक्रमाः यत्र बौद्धसङ्घस्य बौद्धसंस्थानां भिक्षुकगणानां भवति अतीव महत्त्वास्पदा भूमिका बुद्ध कहते हैं भवतु सब मंगलम यानी सबका मंगल हो सबका कल्याण हो यही बुद्ध का संदेश है यही मानवता का पथ है एतस्मिन् हि बौद्ध धम्म संदेश प्रसार परके कार्यक्रम क्रमे नातिचिरमेव समायोजितं गतं प्रथमं एशियावर्ति बौद्ध शिखर सम्मेलनम् संस्कृति मंत्रालयेन अथ अन्ताराष्ट्रिय बौद्ध परिसंघ द्वारा आयोजितस्य एतस्य प्रथमैशिया बौद्ध शिखर सम्मेलनस्य विषयः आसीत् एशिया क्षेत्रस्य सुदृढीकरणाय बौद्ध धम्मस्य भूमिका इति नमस्तस्मे मुनिन्द्राय प्रतित्योपाद देशिने येन नेन विधानेन निषिद्ध उदयवयो निमो देले सिदेले निमे कुया देले इन्द्रे दादो देले बा कुञ्जो सुम्गीताहि एशिया क्षेत्रस्य सामूहिक समावेश्याध्यात्मिक विकासे आधृते एतस्मिन् बौद्ध शिखर सम्मेलने राष्ट्रपति पदासीना द्रौपदी मुर्मुः मुख्यातिथित्वेन उपस्थिता अभवत् अथापि अत्र द्वात्रिंशत् देशानां षष्ट्यधिकैकशतात् अपि अधिक देशानां प्रतिभागिभिः सहभागिता समाचरिता अथ तैः सोत्साहं चर्चा विषयः अपि प्रकाशितः बौद्ध शिखर सम्मेलने राष्ट्रपति पदासीना द्रौपदी मुर्मुः भारतैशिया क्षेत्रस्य आध्यात्मिक सांस्कृतिकेतिहासे बौद्ध धर्मस्य स्थानम् अद्वितीयं प्रतिपादितवती द वेरियस स्कूल्स ऑफ बुद्धिज्म शो द वर्ल्ड हाउ टू काउंटर नैरो सेक्टेरियनिज्म देयर सेंट्रल मैसेज रिमेंस फोकस्ड ऑन पीस एंड नॉन वायलेंस भगवतः बुद्धस्य मूल्यादर्शाः एशियावर्तिराष्ट्राणां कृते बन्धनशक्तित्वेन अथ संस्कृतिसद्भावादीनां प्रसारे सहायकाः सन्ति इति धिया शिखरसम्मेलने अत्र समानस्वरेण भगवतः बुद्धस्य शिक्षादर्शनशास्त्राणां व्यावहारिकं ज्ञानं
प्रमुखतया चर्चितमिति विशेषः। तावदत्र शिखरसम्मेलने एशिया क्षेत्रे सतत विकास मार्गं सुनिश्चेतुं बौद्ध धम्मोपदेशस्य भूमिका पुनरपि परिपुष्टंगता। भगवतः बुद्धस्य धम्मोपदेशपराः सन्देशाः एशिया क्षेत्रं शांति सामंजस्य पूर्णं समृद्धं भविष्यं च प्रति संप्रेरयिष्यन्ति इति बौद्ध शिखर सम्मेलनायोजनेन नूनं हि भवति सिद्धम्। वार्तावली वृत्तं डीडी न्यूज। वार्तावली वीक्षकः, यथा पूर्वकाले महापुरुषाः भारतीय शास्त्रेषु लिखितं ज्ञानं प्रकाशयन्ति स्म, येन शास्त्रज्ञानं साम्प्रतमपि प्रसरति, तथैव वर्तमानसमये अपि सन्ति विविधविद्यानिष्णाताः विद्वांसः, ये हि खलु भारतीयज्ञानविज्ञानप्रसारे सततं सन्ति संलग्नाः। सत्यं, शास्त्रप्रसारे एव संलग्नेषु विद्वत्सु अन्यतमः नन्दकिशोर रघुनाथः पत्तरकिने इत्येषः अद्य अस्माभिः सह संवादार्थम् अस्ति अतिथित्वेन उपस्थितः। तावत् अवलोकयन्तु साक्षात्कारक्रमिकं महोदयेन सह साधितं विशेषसंवादम् एतम्। प्रिय वीक्षकाः, वार्तावल्याम् अद्य अस्माभिः साकं विशेष संवादाय उपस्थितः अस्ति महान् प्राच्यविद् संस्कृतविद्वान् नन्दकिशोर पत्तरकिनेवर्यः। आचार्यवर्य, वार्तावली कार्यक्रमे भवतां हार्दं स्वागतमस्तु। नमो नमः। नमो नमः। आचार्यवर्य, सर्वादौ प्रष्टुम् इच्छामि यत् भवान् भारतीय रिजर्व बैङ्क् इत्यत्र प्रायः 38 वर्षाणि यावत् उद्योगी आसीत्, सहैव संस्कृतम् अधीतवान्, संस्कृतक्षेत्रे बहुभिः सम्मानैः अपि सभाजितः अस्ति भवान्। संस्कृताध्ययने लेखने च भवतः रुचिः कथम् उत्पन्ना? उपाधिपरीक्षाम् उत्तीर्य अहं रिजर्व् बेङ्क् मध्ये मया प्रवेशः कृतः। तदा यदा संस्कृतविषये मम रुचिः आसीत् तेन अहं प्रचोदितः संस्कृतभाषाप्रचारसभायां तत्र गत्वा संस्कृतस्य किञ्चित् विचारः, किञ्चित् चिन्तनं तत्र भवति स्म। तस्मिन् विषये मया तत्र सहभागः गृहीतः। संस्कृतभाषाप्रचारसभायां यदा मम प्रवेशः जातः तदा संस्कृतभाषाप्रचारसभायाः संस्कृतभवितव्यं नाम एकं मुखपत्रमासीत्। तस्मिन् मुखपत्रे मया लेखनं प्रारब्धम्। एतादृशं संस्कृतविषये मम कार्यशीलत्वं तत्र वर्धितमासीत्। आचार्यवर्य, सद्यैव भवता लिखितं पुस्तकं प्राच्यप्रभा भारतविद्या च इति लोकार्पितं गतं, किमस्ति अस्य ग्रन्थस्य वैशिष्ट्यम्? एतस्य ग्रन्थस्य इदं वैशिष्ट्यं वर्तते यतोहि विश्वप्राच्यविद्यापरिषदः प्रथमम् अधिवेशनं पारिनगरे ईसवीये 1873 वर्षे जातं। तदनु प्राच्यविद्याध्ययनं यद् यूरोप देशे प्रारब्धं, तत्र प्राच्यविद्यायां ये रताः पाश्चात्याः पण्डिताः, जर्मन्, फ्रेञ्च्, आङ्ग्लपण्डिताः, तेषाम् अध्ययनं प्रति अधिवेशने, प्रत्येकम् अधिवेशनं स्फुटमासीत्। ततः आरभ्य शतवर्षात्मकः कालखण्डः तत्र जातः। तर्हि 1973 यावत् यूरोप देशे यानि प्राच्यविद्यायाः, विश्वप्राच्यविद्यायाः परिषदः यानि अधिवेशनानि जातानि, तेषु अधिवेशनेषु यत् वैदुष्यं फ्रेञ्च्, जर्मन्, डच्, इटालियन् विदुषां प्रस्फुटितमासीत्, तस्य वैदुष्यस्य एकम् ऐतिह्यं समालोचनं मया तत्र लिखितं। एतत् तस्य पुस्तकस्य वैशिष्ट्यं वर्तते। अस्मिन् वैदुष्ये विदुषां कापि वैदुष्यस्य परम्परा दृश्यते, तदपि तत् वैशिष्ट्यम्। एतावधि शतवर्षात्मके काले 21 अधिवेशनानि सञ्जातानि। तत्र यूरोपीयविद्वद्भिः सह भारतीयाः विद्वांसाः अपि तत्र भागं गृह्णन्ति स्म, तेषामपि वैदुष्यं तत्र प्रकटितं दृश्यते। अनेन
तत्र प्राच्यविद्यायाः तदङ्गभूतायाः भारतविद्यायाः कापि अनन्या परम्परा तत्र अवलोकयितुम् अस्माभिः शक्यते। मान्यवर, प्राच्यविद्या, भारतविद्या, संस्कृतविद्या इत्येतेषां पदानां तात्पर्यं किमस्ति? प्राच्यविद्या, भारतविद्या, संस्कृतविद्या इति पदत्रयम् अन्योन्याश्रयेण सम्बध्यते। प्राच्यविद्या नाम प्राच्यदेशेषु पूर्वदेशेषु या संस्कृति, कला, धर्म, तत्वज्ञान आदि प्रसृतमासीत् तेषाम् अध्ययनं प्राच्यविद्यायाम् अन्तर्भूतं वर्तते। भारतविद्या नाम भारतभूभागेषु या कला, संस्कृतिः, धर्म, तत्वज्ञानं, साहित्यञ्च प्रसृतम् एतेषां सर्वेषाम् अध्ययनं भारतविद्यायाम् अन्तर्भूतं विद्यते। संस्कृतविद्या नाम संस्कृतभाषायां तत् अन्तर्गतपालिप्राकृतादिभाषायां ये ग्रन्थाः संस्कृतभाषायां विरचिताः वर्तन्ते अथवा पालिभाषायां प्राकृतभाषायां विरचिताः वर्तन्ते ते भवतु नाम मुद्रिताः वा मातृकास्थिताः तेषाम् अध्ययनं संस्कृतविद्यायां तत्र तेषाम् अध्ययनम् अन्तर्भूतं विद्यते। मम अग्रिमः प्रश्नः अस्ति यत् पाश्चात्यदेशे भारतीयज्ञानपरम्परायाः संस्कृतेश्च विषये कीदृशी दृष्टिः अस्ति, पाश्चात्यानां प्रभावश्च कथमस्ति? संस्कृतस्य पाश्चात्यानां बोधः अष्टादशशतकस्य उत्तरार्धे एव जातः। यथा कल्कत्तानगरे सर् विलियम् जोन्स् महोदयेन एशियाटिक् संस्था स्थापिता, तत्र एकं भाषणं तेन प्रदत्तं। तस्य भाषणावसरे सः उक्तवान्, संस्कृत वाट् एवर् बीट्स् एण्टिक्विटी इस् आफ् ए वण्डर्फुल् ओरिजिन्, इट् ईस् मोर् पर्फेक्ट् देन् ग्रीक्, मोर् कापियस् देन् लेटिन् एण्ड् मोर् एक्स्क्विसिट् देन् ईदर्। संस्कृतभाषायाः परिपूर्णत्वं विज्ञाय पाश्चात्याः संस्कृतं प्रति आकृष्टाः, संस्कृतस्य ग्रन्थाः तत्र पाश्चात्यदेशं गताः, तैः संस्कृतस्य व्याकरणसुबद्धं संस्कृतगतं तत्त्वज्ञानं, शास्त्रं, शास्त्राणि आलोढ्य तेषां मध्ये संस्कृतविषये काचन अनुकूलता वा तत्र रुचिः सञ्जातः। तत्र या भाषाः यूरोपदेशे वर्तन्ते तदा वर्तन्ते स्म तेषां तौलनिकमध्ययनं विधाय तेषां प्रवृत्तिः सम्मजायत। तेन कम्पेरेटिव् फैलोलजि, तौलनिकं भाषाशास्त्रं नाम एका ज्ञानशाखा तैः प्रवर्तिता। आचार्यवर्य, पाश्चात्यविद्वद्भिः चिन्तिता संस्कृताध्ययनस्य रीतिः इति विषये अस्मद्दर्शकान् बोधयतु कृपया। संस्कृतस्य अध्ययनस्य पाश्चात्यये एका रीतिः तत्र प्रमाणिता वर्तते, प्रसृता वर्तते, सा तु सचिकित्सावृत्तिः। तत्र तौलनिकीं दृष्टिम् आधृत्य या भाषाः तत्र वर्तन्त, लेटिन्, ग्रीक् इत्यादयः, तासां भाषाणां संस्कृतभाषातर तुलनां कृत्वा तत्र ते तासु भाषासु किमपि साम्यं विद्यते इति तेषां रीतिः आसीत्, इति तेषां मतम् आसीत्, तस्य अध्ययनं दैवीतम्। अन्यच्च संस्कृते विशिष्य वेदवाङ्मये देवतावर्णनं विद्यते, तत्र पाश्चात्य पुराविद्यायां तत्र मैथोलजि मध्ये देवतानां नामानि सन्ति, तर्हि ताः देवताः वैदिकदेवताः एतासां देवतानां तत्र तौलनिकं मध्यं विधाय तैः तौलनिकं पुराणशास्त्रम् इति एका ज्ञानशाखा तैः संवर्धिता, तस्य संस्कृतस्य अध्ययनस्य तत् दृष्टफलं वर्तते। आचार्यवर्य, अस्मत् कार्यक्रमाय भवता समयः कल्पितः, तदर्थं वार्तावलीदलपक्षतः, दूरदर्शनपरिवारपक्षतः अहं धन्यवचांसि ज्ञापयामि। नमो नमः। इदं मे महद्भाग्यं यत् वार्तावल्याः कार्यक्रमे अहम् आहूतः, अहं तदर्थं वार्तावलीदलाय मे धन्यवादां प्रयच्छामि। नमो नमः। दर्शकाः,
अधुना अन्तं प्रति गच्छति कार्यक्रमे एतस्मिन् कालः सम्प्राप्तः संस्कृतसङ्गीत प्रस्तुतिक्रमं प्रति तावत् सुन्दरस्वरभूषितं ससंस्कृतं सङ्गीतं कर्णगोचरीकर्तुं भवन्तु सर्वथा सज्जिताः अथ अवलोकयन्तु साम्प्रतं संस्कृतनिर्झरीम् वीक्षकाः विविध प्रभागभूषिते संस्कृत संबलिते अद्यतने कार्यक्रमे एतावदेव कार्यक्रमः एषः भवतां कृते कथं हि आसीत् प्रेरणाप्रदः इति अधोलिखिते संकेते विलिख्य अवश्यं सूचयन्तु समेधमाने शैत्ये स्वात्मानं संरक्षन्तां स्वस्थतां च समाश्रयन्तां तावत् दिवसे नैव तत्कुर्यात् येन रात्रौ सुखं वसेत् यावत् जीवं च तत्कुर्यात् येन प्रेत्य सुखं वसेत् नमो नमः Chirabacha sa prachur nandanam vilasati Rasavandanam vilasati Vim